कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ चतुर्दशोऽध्यायः। ब्रह्मोवाच नौमीड्यते ब्रवपुषे तडिदम्बराय गुञ्जावतंशपरिपेच्छलसन्मुखाय वन्यस्रजे कवलवेत्रविषाणवेणु लक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेशे महित्ववशितुं मनसान्तरेण साक्षात् तवैव किमुतात्मसुखानुभूते ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्तां स्थाने स्थिता श्रुतिगतां तनुवाङ्मनोभिर्ये प्रायशो जितजितोऽप्यसितैस्त्रिलोक्याम् श्रेयस्तुतिं भक्तिमुदश्यते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामशौ क्लेशल एव शिष्यते नान्यद्यथा स्थूलतुषावघातिनां पुरेह भूमन्वहवोऽपि योगिनस्त्वदर्पिते निजकर्मलब्धया विबुध्य भक्त्यैव कथोपनीतया प्रपेदिरिञ्जुच्युतते गतिं परां तथापि भूमन्महिमा गुणश्यते विवोद्धुमर्हत्यमलान्तरात्मभिः अविक्रियास्वानुभवादरूपतो यनन्यबोध्यात्मतया न चान्यथा गुणात्मनमस्तेऽपि गुणान् विमातुं हितावतीर्णस्य क ईशरेष्य कालेन यैर्वा विमिताः शुकल्पैर्भूपांशवक्षेमि हि काद्युभाषः तत्तेऽनुकम्पां सुसमीक्षमाणो भुञ्जान एवात्मकृतं विपाकं हृद्वाग्वपुर्भिर्विदधन्नमस्ते जीवेतयो मुक्तिपदे सदाय भाक् पश्येष मे नार्यमनन्त आद्ये परात्मनि त्वय्यपि मायिनी मायां वितत्येक्षितुमात्मवैभवं ययं कियानेक्षमिवार्चिराग्नौ अतक्ष्मस्वाच्युत मे रजो भुवो यजाननस्त्वत्पृथगीशमानिनः अजावले पान्धतमोऽन्धचक्षुष एषोऽनुकम्प्यो मयि नाथवानिति क्वाहं तमोहमहदङ्खचराग्निवार्भू संवेष्टिताण्डघटसप्तवितस्तिकायः क्वेदृग्विधा विगणिताण्डपराणुचर्या वाताध्वरोमविवरस्य च ते महित्वम् उक्षेपणं गर्वगतस्य पादयो किं कल्पते मातुरदोक्षजागशे किमस्ति नास्ति व्यपदेशभूषितं तवास्ति कुक्षे कियदप्यनन्तः जगत्त्रयान्तो ददि सम्प्लवोदे नारायणस्योदरनाभिनालात् विनिर्गतोऽज्यस्त्विति वाङ् न वै मृषा किं त्वीश्वर त्वन्न विनिर्गतोऽस्मि नारायणस्त्वं न हि सर्वदेहिनाम् आत्माश्यधीशाखिललोकसाक्षी नारायणोऽङ्गं नरभूजलायनात् तच्चापि सत्यं न तवैव माया तच्चेज्जलस्तं तव सज्जगद्वपुः किं मेन दृष्टं भगवंस्तदैव किं वा सुदृष्टं हृदि मे तदैव किं नो शपद्येव पुनर्व्यदर्शि अत्रैव मायाधमनावतारे यस्य प्रपञ्चस्य बहिस्फुटस्य कृष्णस्य चान्तर्जठरे जनन्या माया त्वमेव प्रकटीकृतं ते
यस्य कुक्षौ इदं सर्वं सात्मं भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं मायया विना अद्यैव त्वदृतेश्य किं मम न ते माया त्वमादर्शित मे कोशी प्रथमं ततो व्रजसुहृद् वत्सा समस्ता अपि तावन्तोऽसि चतुर्भुजास्तदखिलैः साकं मयोपाश्रितास्तावन्त्येव जगन्त्यभूस्तदमितं ब्रह्माद्वयं शिष्यते अजानतां त्वत्पदवीमनात्मनम् आत्मानमात्मा भासि वितत्य मायां सृष्टा विवाहं जगतो विधान इव त्वमेषोऽन्त इव त्रिनेत्रः सुरेष्ववृषिष्वीश तथैव नष्वपि त्र्यक्षुयादस्वपि ते जनस्य जन्मा सतां दुर्मदनिग्रहाय प्रभो विधात सदनुग्रहाय च को वेत्ति भूमन् भगवन् परात्मन् योगेश्वरोतिर्भवतस्त्रिलोक्यां क्व वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायां तस्मादिदं जगदशेषमसत्स्वरूपं स्वप्नाभमस्तधिषणं पुरदुःखदुःखं त्वय्येव नित्यसुखबोधतनावनन्ते मायात उद्यदपि यत् सदिवा बभाति एकस्त्वमात्मा पुरुषः पुराणः सत्य स्वयं ज्योतिरनन्त आद्यः नित्योऽक्षरोऽजस्रसुखो निरञ्जनः पूर्णोऽद्वयो मोक्त उपाधितो मृतः एवं विधं त्वां सकलात्मनामपि स्वात्मानमात्मात्मतया विचक्षते गुरुवर्कलब्धोपनिषत्सु चक्षुषा ये ते तरन्तीव भवान्नताम्बुधिम् आत्मानमेवात्मतया विजानतां तेनैव जातं निखलं प्रपञ्चितं ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवा भवौ यथा अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौ स्तरितज्ञभावात् अजस्रचित्यात्मनि केवले परे विचार्यमाणे तरणाविवाहनि त्वामात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अहोग्यजनताज्ञताः अन्तर्भवेनन्तभवन्तमेव यतत्यजन्तो मृगयन्ति सन्तः असन्तमप्यन्त्यहिमन्तरेण सन्तं गुणं तं किमुयन्ति सन्तः अथापि ते देवपदाम्बुजद्वय प्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्य एकोऽपि चिरं विचन्वन् तदस्तु मे नाथ स भूरिभागो भवेत्र वान्यत्र त्वातिरश्यां येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम् अहोति धन्या व्रजगोरमण्यः स्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सतरात्मजात्मना यत्रप्ययेद्यापि न चालमद्भराः अहो भाग्यं नन्दगोपव्रजौकशां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनं येषां तु भाग्यमहिमाच्युतदावदास्ता मेकादशैव हि वयं वत भूरिभागाः एतद्रशीकचषकैरशकृत्पिबामः सर्वादयोङ्ग्रयुदजमध्वमृतासवं ते तद्भूरिभाग्यमिह जन्म किमप्यटव्यां यद्गोकुलेऽपि कृतमाङ्घ्रिरजोऽभिषेकं यज्जीवितं तु निखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पदरजश्रुतिमृग्यमेव
येषां घोषनिवासिनामुत भवान् किं देवरातेति न चेतो विश्वफलात् फलं त्वदपरं कुत्राप्ययन् मुह्यति सद्वेषादिव पूतनापि शकुला त्वामेव देवा पिता यद्धामार्थसुहृत्प्रियात्मतनय प्राणाशयास्त्वत्कृते तावद्रागादयस्तेनास्तावत्काराग्रहं ग्रहं तावन्मोहोऽङ्घ्रिनिगडो यावत् कृष्ण न ते जनाः प्रपञ्चं निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्नो जनतानन्द छन्दोऽहं प्रथितुं प्रभो जानन्त एव जानन्तु किं बहुक्त्या न मे प्रभो मनसो वपुषो वाचो वैभवं तव गोचरः अनुजानीहि मां कृष्ण सर्वं त्वं वेत्सि सर्वदृक् त्वमेव जगतां नाथो जगदेतत्तवार्पितं श्रीकृष्णवृष्णिकुलपुष्करजोषदायिन् क्ष्मानिर्जरद्विजपशुदधिवृद्धिकारिन् उद्धर्मसार्वरहरक्षितिराक्षसध्रुगाकल्पमार्कमहन् भगवन्नमस्ते। श्रीशुक उवाच इत्यविष्टूय भूमानं ते परिक्रम्य पादयोः नत्वाभीष्टं जगद्धाता स्वधाम प्रत्यपद्यत ततोऽनुज्ञाप्य भगवान् स्वभुवं प्रागवस्थितान् वत्सान् पुलिनमानिन्ये यथा पूर्वशखं स्वकम् एकस्मिन्नपि यातिब्दे प्राणेशं चान्तरात्मनः कृष्णमाया हता राजन् क्षणार्धं मे निरेर्भकाः किं किं न विस्मरन्तीह मायामोहितचेतसः यन्मोहितं जगत्सर्वम् अभीक्ष्णं विस्मृतात्मकम् ऊचुश्च सुहृद कृष्णं स्वागतं ते तिरंहसा नैकोप्यभूजि कवल एहीत साधुभुज्यतां ततो हसन् हृषीकेशो भ्यवहृत्य सहारभकैः दर्शयंश्चर्माजगरं न्यवर्ततवनाद्व्रजं वरः प्रसूननवधातु विचित्रिताङ्गः प्रोद्दामवेणुदलसङ्गरवोत्सवाढ्यः वत्सान् गणन्ननुगगीतपवित्रकीर्ति गोपीर्द्रगुत्स्रवदर्शि प्रविवेशगोष्ठम् अद्यानेन महाव्यालो यशोदानन्दसूनुना हतो विता वयं चास्मात् इति बालाव्रजे जगुः राजोवाच ब्रह्मन् परोद्भवे कृष्णे इयान् प्रेमा कथं भवेत् यो भूतपूर्वस्तोकेषु सोद्भवेष्वपि कथ्यताम् श्रीशुक उवाच सर्वेषामपि भूतानां नृपस्वात्मैव वल्लभः इतरे प्रत्यवित्याद्यात् तद्वल्लभतयैव हि तद्राजेन्द्र यथा स्नेह स्वस्वकात्मनि देहिनां न तथा ममतालम्बी पुत्रवित्तग्रहादिषु देहात्मवादिनां पुंसाम् अपि राजन्यसत्तम यथा देह प्रियतमस्तथा न यनुये च तं देहोऽपि ममता भाक्चेत् तर्हसौ नात्मवत्प्रियः यज्जीयत्यपि देहेऽस्मिन् जीविताशावलीयसि तस्मात् प्रियतमः स्वात्मा सर्वेषाम् अपि देहिनां तदर्थमेव सकलं जगदेतच्चराचरं कृष्णमेनमेवेहि त्वाम् आत्मानम् अखिलात्मनां जगद्धिता यशोऽप्यत्र देही वा भाति मायया वस्तुतो जानतामत्र कृष्णं स्थाणुचरिष्णु च भगवद्रूपमखिलं नान्यद्वस्त्विह किञ्चन सर्वेषाम् अपि वस्तूनां भावार्थो भवति स्थितः तस्यापि भगवान् कृष्णः किमतद्वस्तुरूप्यतां
समाश्रिताये पदपल्लवप्लवं महत्पदं पुण्ययशो मुरारेः भवाम्बुधिर्वत्सपदं परं पदं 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 यद्विपदां न तेषाम् एतत्ते सर्वमाख्यातं यत्पृष्टोऽहमिह त्वया यत्कौमारे हरिकृतं पौगण्डे परिकीर्तितम् एतश्रुहद्भिश्चरितं मुरारेरघार्धनं साद्वलजे मनं च व्यक्तेतरद्रूपमजोर्भविष्टवं शृण्वन् गणन्नेति नरोऽखिलार्थान् एवं विहारै कौमारैः कौमारं जहतुर्व्रजे निलायनै सेतुबन्धे मर्कटोप्लवनादिभिः। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे ब्रह्मस्तुतिर्नाम चतुर्दशोऽध्याय। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः।